श्रीमान् श्रीमान्वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सन्निधत्ताम् सदाहृदि प्रपद्येतम् गिरिं प्राय श्रीनिवासानुकम्पया इक्षुसारश्रवन्त्येव यन्मूर्त्या शर्करायितं प्रपद्येतम् गिरिं प्राय श्रीनिवासानुकम्पया इक्षुसारश्रवन्त्येव यन्मूर्त्या शर्करायितम् विगाहे तीर्थबहुळाम् शीतलाम् गुरुसन्ततिम् श्रीनिवासदयाम्भोधि परीवाहपरम्पराम् कृतिनः कमलावासकारुण्यैकान्तिनो भजे धत्ते यत्सूक्तिरूपेण त्रिवेदी सर्वयोग्यताम् पराशरमुखान् वन्दे भगीरथनये स्थितान् कमलाकान्तकारुण्य गङ्गाप्लावितमद्भिधान् शेषविघ्नशमनम् अनीकेश्वरमाश्रये श्रीमतः करुणाम् बोधौ शिक्षा श्रोत इवोत्थितम् समस्तजननीम् वन्दे चैतन्यस्तन्यदायिनीम् श्रेयसीम् श्रीनिवासस्य करुणामिव रूपिणीम् वन्दे वृषगिरीशस्य महिषीम् विश्वधारिणीम् तत्कृपाप्रतिघातानाम् क्षमया वारणम्यया निशामयतु माम् नीलायद्भोगपटलै ध्रुवम् भाविषम् श्रीनिवासस्य भक्तदोषेश्वदर्शनम् कमप्यनवधिम् वन्दे करुणा वरुणालयम् वृषशैलतटस्थानाम् स्वयम् व्यक्तिमुपागतम् अकिञ्चन निधिम् सूतिम् अपवर्ग त्रिवर्गयोः अञ्जनाद्रीश्वरदयामभीष्टौमि निरञ्जनाम् अग्रे सरबोधविरचिता लोकां, स्वाधीनवृषगिरीशाम् स्वयम् प्रभूताम् प्रमाणयामिदयाम् अपि निखिल लोकसुचरितमुष्टिम् दयधुरितमूर्छनाजुष्टम् सञ्जीवय सुदये माम् अञ्जनगिरिनाथ रञ्जनी भवति भगवदिदये भवत्या वृषगिरिनाथे समाप्लुते तुङ्गे अप्रतिकमज्जनानाम् हस्तालम्बो मदालसाम् मृग्यः कृपणजनकल्पलतिकाम् कृतापराधस्य वृषगिरिनाथ वृषगिरिनाथदये त्वाम् विदन्ति संसारतारिणीम् विबुधाः वृषगिरिगृहमे निपुणाः बोधबलैश्वर्यवीर्यशक्तिमुखाः दोषा भवेयुरेते यदिना मदये त्वया विना भूताः आसृष्टिसन्ततानाम् अपराधानाम् निरोधिनीम् जनरः पद्मासहायकरुणे प्रति सञ्चरकेलिमाचरति अचिरविशिष्टान् प्रलये जन्तूनवलोक्य निर्वेदा करणकले बरयोगम् वितरसि वृषशैलनाथ करुणे त्वम् अनुगुणदशार्पितेन श्रीधरकरुणे समाहित स्नेहा शमयसि तमः प्रजानाम् शास्त्रमयेन स्थिरप्रदीपेन रुढा वृषाचलपते पादे मुखकान्तिपत्रलच्छाया करुणे सुकयसि विनतान् कटाक्षविटपैः करा नयने वृषाचलेन्दोः तारामैत्रीम् ददा नया करुणे दृष्टस्त्वयैव जनिमान् अपवर्गमकृष्टपथ्यमनुभवति समयोपनतैस्तव प्रवाहैः अनुपम्पे कृतसम्प्लवाधरित्री शरणागतसस्य मालिनीयम् वृषशैले च कृषीबलम् दिनोति फलशोधति भवत्याः करुणे सन्मतिमन्तसंस्कृतायाः अमृतांशमवै दिव्यदेहम् मृतसञ्जीवनमञ्जना च लेन्दोः त्वम् वृषशैलाधिपते स्वभावभूता प्रलयारभटी नटीम् सदीषाम् प्रसभाम् ग्राहयधि प्रसक्तिलास्यम् प्रणतः प्रतिकूलमूलगाति प्रतिघः कोऽपि वृषाचलेश्वरस्य कळमेयवसा पचाय करुणे किम् करताम् तवोपयाति अबहिष्ठतनिग्रहान् विदन्तः कमलाकान्तगुणा स्वतन्त्रतादीन् अविकल्पमनुग्रहम् दुहाना भवतीमेव दये भजन्ति सन्तः कमला निलय त्वया दयालुः करुणे निष्करुणा निरूपणे त्वम् अत एव हितावकाशिताना दुरितानाम् भवति स्वदेव भीतिः वृषशैलाधिपतिर्विजृम्बितोष्म पुनरेव दये क्षमा निनैः भवतीमाद्रियते भवत्यधीनैः करुणे दुरितेषु मामकेषु प्रतिकारान्तरदुर्जयेषु खिन्नः कवचायितया त्वयैव शार्गी विजयस्थानमुपाश्रितो वृषाद्रिम् मयि तिष्ठति दुष्कृताम् प्रदाने मितदोषानि तरान् त्वम् अपराधगणैरपूर्णभुक्षिः कमलाकान्तदये कथम् भवित्रि अहमज्ञपराधचक्रवर्ती करुणे त्वं च गुणेषु सार्वभौमि विलुषी स्थितिमीदृशीं त्वयं मा अशिथिलकरणेऽस्मिन् अक्षतश्वासवृत्तौ वासमासादयेयम् वृषगिरिकटकेषु व्यञ्जयत्सुप्रतीतैः मधुमथनदये त्वाम् वारिधाराविशेषैः अविदितनिजयोगक्षेममात्मानभिज्ञम् गुणलवरहितम् माम् गोप्तुकामादये त्वम् परवति चतुरैस्ये विभ्रमै श्रीनिवासे बहुमतिमणपायाम् निन्दसि श्रीधरण्योः फलवितरणदक्षम् पक्षपातानभिज्ञम् प्रगुणमनुविधेयम् प्राप्य पद्मासहायम् महदिगुणसमादेमानपूर्वम् दये त्वम् प्रतिवदसि यताधम् पाप्मनाम् मामकानाम् अनुभविमघौघम् नालमागामि कालः प्रशमैरुमशेषम् निष्क्रियाभिर्न शक्यम् स्वयमिति हृदये त्वम् स्वीकृत श्रीनिवास शिथिलित भवभीति श्रेयसे जायसेनः अवतरणविशेषैरात्मलीलापदेशैः अवमतिमनुकम्पे मन्दचित्तेषु विन्दन् वृषभशिखरिनाथ त्वन्निदेशेन नूनम् भरति शरणभाजाम्भाविनो जन्मभेदान् परहितमनुकम्पे भावयन्त्याम् भवत्याम् स्थिरमनुपतिहार्दम् श्रीनिवासो दधानः ललितरुचिषु लक्ष्मीभूमिनीलासु नूनम् प्रतयसि बहुमानं त्वत्प्रति छन्द बुद्ध्या दृशगिरिसविधेषु व्याजसोवासभाजा दुरितकलुषितानां दूयमानादये त्वम् करणविलय काले कान्तिशीकस्मृतीनां का स्मरयसि बहुलीलं माधवम् सावधाना दिशि दिशि गतिविद्धिर्देशिकैर्मीयमाना स्थिरतरमनुकम्पे स्यानलग्ना पुनैस्त्वम् परिगतवृषशैलम् पारमारोपयन्ति भवजलधिगता न पोतपात्री भवित्री परिमितपरसङ्गात्राणि न किम्पनाः निगमविपणि मध्ये नित्यमुक्तानुशक्तम् प्रसदनमनुकम्पे प्राप्तवत्या भवत्या वृषगिरिहरिनीलम् व्यञ्जितम् निर्विशन्ति त्वयि बहुमरीहीनश्रीनिवासानुकम्पे जगति गतिमिहान्याम् देवि सम्मन्यतेयः सकलविबुधसिन्धौ सन्निकर्षे वहन्त्याम् शमयति मृगतृष्णा वीचिका पिपासाम् आज्ञाम् ख्यातिम् धनमनुचरानाधिराज्याधिकम् वा काले दृष्ट्वा कमलवसतेरप्य किञ्चित् कराणि पद्माकान्तम् पालनेनन्यसाध्ये साराभिज्ञा जगति कृतिनः संशयन्ते दये त्वाम् प्राजापत्य प्रभृति विभवम् प्रेक्ष्य पर्याय दुःखम् जन्माकाङ्क्षम् नृषगिरिवने जत् मुषाम् वा आशासानाः कतिचन विभो त्वत्परिष्वङ्गधन्यैः अङ्गीकारम् क्षणमपि दये हार्दतुङ्गैरपाङ्गैः नाभि पद्मस्पुरणसुभगानव्यनीलोत्पलाभा क्रीडाशैलम् कमपि करुणे वृण्वती वेङ्कटाख्यम् सीता नित्यम् प्रसहनवती श्रधानावगाह्य दिव्या काचित् जयति महति दीर्घिका तावकीना यस्मिन् दृष्टे तदितरसुखैर्गम्यते गोष्पतत्वम् सत्यम् ज्ञानम् त्रिभिरवधिभिर्मुक्तमानन्दसिन्धुम् स्वस्वीकारा तमिह कृति न सूरिबृन्दानुभाव्यम् नित्या पूर्वम् निधिमिव दये निर्विशन् व्यञ्जनाद्रौ सारम् लब्ध्वा कमपि महत श्रीनिवासाम्बुराशेः काले काले घनरतवती कालिके वानुकम्पे व्यक्तोन्मेषा मृगपतिगिरौ विश्वमाप्याययन्ति शीलोपज्ञम् शरति भवति शीतलम् सद्बुनौघम् भीमे नित्यम् भवदलनिधौ मज्जताम् मानवानाम् आलम्बार्थम् वृषगिरिपतित्वन्मिदे शास्त्रयुङ्क्ते प्रज्ञासारम् प्रकृतिमहता मूलभागेन जुष्टम् शाखाभेदै सुभगमनकम् शाश्वतम् शास्त्रपाणिम् विद्वत्सेवाकतकनिकषेर्गीतपङ्काषयानाम् पद्माकान्तः प्रणयति दये दर्पणम् ते स्वशास्त्रम् लीला दक्षाम् स्वदनवसरे लालयन् विप्रलिप्ताम् मायाशास्त्राण्यपि दमयितुम् तत्र भन्नप्रतीपान दैवाप्राप्ते विषगिरितटम् देहिनि त्वन्विदानात् स्वामिन् पाहीत्यवशवचने विन्दते स्वापमन्त्यम् देव श्रीमान् विषदिकरुणे दृष्टिमिच्छन् त्वदीयाम् उद्धातेन श्रुतिपदिशतामुत्तरेणाभिमुख्यम् श्रेयस्तुतिम् सकृतविदये सम्मतान्यस्य कीन्ते शीतोदारामलपतजनश्रीवासस्य दृष्टिम् देवादीनामयम नृणताम् देहवत्त्वेऽपि विन्दन् बन्धान्मुक्तो बलिभिरनगैः पूर्यते तत्प्रयुक्तैः दिव्यापाङ्गम् दिशति करुणेयेषु सद्देशिकात्मा क्षिप्रम् प्राप्ता विषगिरिपतिम् क्षत्रबन्ध्वादयस्ते विश्वाचार्या वृशिवमुखा मन्ये माता जडैव सुते वत्सला मादृशे त्वम् अधिकृपणो विजन्दुरधिगम्यदये भवति अशिथिलधर्मसेतुपदवीम् रुचिरामचिरात् अमितमहोर्निजालमचिलङ् भवाम्बुनिधि भवति वृषाचलेश पदपत्तन नित्यधनि अभिमुखभावसम्परभिसम्भविनाम्भविनाम् क्वचिदुपलक्षिता क्वचितमङ्गुरगूढगतिः विमलरसा वहा भवति तपदि सरस्वतीव शमयस्य गमप्रतिगम् अपि करुणे जनस्य तरुणेन्दु विभूषणता अपि कमलासनत्वमपि दाम वृषाग्निपतेः सरतमता वशेन तनुते ननुते विततिः परहितवश्मना परिपथेलिमसेळिमति धृतभुवनादये त्रिविदधस्यनुकूलधरा वृषगिरिनाथपादपलिरम् भवती भवति अविदितवै भवापि सुरसिन्धुरिवातनुते कृतवगाहमानमवतापमपापमपि दिवसमाश्रिता निखिललोकसमृद्धि करि भजतकुलमुद्रुजगतिः परितप्तहिता प्रकटितः समस्य कमठाद्यवतारशता विभुधसरिक्षियं वृषगिरीश दये वहसि जगति मितम् पचा त्वदितरा दु दये तरला फलनियमोज्झिता भवति सन्तपणाय पुनः सुल्यनिरङ्कुशप्रशगणादिविभूतिमति वितरसि देहिनाम् निरवधिम् शैलनिधिम् सकरुणलौकिकप्रभुपरिग्रह निग्रहयोः नियतिमुपाधिचक्रपरिवृत्तिपरम्परया प्रियवमहीतरेशकरुणे वितरङ्गयताम् सुजिमितसम्पदि त्वयि कथम् भविता विषयः वृषगीकृष्णमेघजनिताम् जनितापहराम् त्वदभिमतिम् सुवृष्टिमुपजीव्य निवृतदृशः बहुषु जलाशयेषु बहुमानमपोह्यदये न जहति सत्पदम् जगति चातकवत्कृतिनः स्वदुदयतूलिकाभिरमुना वृषशैरजुषा स्थिरचरशिल्पिनैव परिकल्पितचित्रदियः यतिपदियामुनः प्रभृदय प्रदयन्ति दये जगति हितम् ननत्वयि भरण्यसनादधिकम् मृदुहृदये दये मृदितका महिदे महिदे मृतविभुजे बुधे शोभिदत्तात् मधुरे मधुरे वृषगिरिताभौ मयिते महति భౌపనిదే నిేహి వవమూలహరాం లహరి అకూపారే రేకోదక సమయ వైతంతికజవై అనిర్వాప్యాం క్షిప్రాం క్షపయితుమవిఖ్య బడబా తృపేతృత్ ప్రతిమవృష పృథ్వీధరపతి స్వరుద్వైగుణ్యుణ నిజబిందు ప్రభవతి వివిత్ వేతాళీ విగమ పరిశుద్ధే హృదయే పటు పాక ప్రచపితా నమన్ తారాయణ శిఖరి కూటస్థకరుణే నిరుద్ధ్వద్రోహా నృపతి సుతనీతి నహతి అన్యాధీన సన్ భవతి పదతంత్ర ప్రణమతృపేద్రష్టా నగనయతి తేషామపకృతి పది నిగళం కృపే కాకస్ైకం హతమితి స్మ నయనం విలీన స్వాతంత్ర్యో వృషిరిపతిస్వద్హృతి విశద్యే దేవో జనితసు దండనగతి నేత కపికలపతి కాపి శబరి కుచేల కుబ్జా వ్రజయువత యో మాలృతి అమీషా నిమ్నం వృషగిరి పటేరున్నతిమ ప్రభూత ప్రసభమనుకం పే సమయసియ దృష్టిం వజతి పరమేష్ నిజపదే वहन्मूर्तिरष्टौ विहरति मृडानि परिभृडः विभर्ति स्वा राज्यम् ऋषशिखरि शृङ्गारि करुणे क्षुणासीरो दये दुग्धो धन्वत्य सिन्धुनयतः